सर्वबाधाप्रशमनं त्रैलोक्यस्याखिलेश्वरी एवमेव तया कार्यमस्माद्वैरिविनाशनं वैवशते अन्तरे प्राप्ते अष्टाविंशतिमे युगे शुम्भनिशुम्भौ च वान्यावुत्पत्तस्य एते महासुरौ नन्दगोपगृहे जाता यशोदागर्भसम्भवा ततस्तौ नाशयिष्यामि विन्ध्याचलो निवासिनी पुनः अतिरौद्रेण रूपेण पृथिवी महातले अवतीर्य हनिष्यामि वैप्रचित्तांस्तु दानवान् भक्षयन्तः च तानुगान् वैप्रचित्तान् महासुरान् रक्तादन्ता भविष्यन्ति दारिमकुसुमोपमाः ततः मां देवताः स्वर्गे मर्त्यलोके च मानवाः स्तब्यन्तु वाज्झरिष्यन्ति सततां रक्तदन्तिकां भूयश्च शतवार्षिका मनावृष्टं मनम्भसि मुनिभिः संस्तुता भूमौ सम्भविष्याम्ययोनिजा ततः सतेर्नेत्राणां निरक्षिष्यामि जन्मनीन् कीर्तयिष्यन्ति मनुजाः सतीक्षिमीति मां ततः अहम् अखिलं लोकमात्मदेह समुद्भवै भरिष्यामि सुरा शाकैरावृष्टो प्राणधारकै शाकम्भरीति विख्यातिं तदा जयस्य मह्यं भुवि तत्र एव च बोधिष्यामि दुर्गमाख्यां महासुरं दुर्गादेवीति विख्यातं तन्मे नाम भविष्यति पुनश्च अहं यदा भीमं रूपं कृत्वा हिमाचले रक्षांसि क्षययिष्यामि मुनीनां त्राणकारणात् तदा मां मुनयो सर्वेस्तस्यन्त्य नम्रमूर्तय भीमादेवीति विख्यातं तन्मे नाम भविष्यति यदा ऋणक्षत्रैलोक्यमहाबाधं करिष्यति तदा अहं भ्रामरं रूपं कृत्वा असङ्ख्यशतपदं त्रैलोक्यस्य हितार्थाय बोधिष्यामि महासुरं भ्रामरीति च मां लोकोस्तदास्तस्यन्ति सर्वथा इत्थं यदा यदा बाधा